ॐ सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। ॐ श्रीगुरुभ्यो नमः। नृपालिमौलिव्रजरत्नकान्ति सर्वीतिराजजशकन्यकाभ्यां नृपत्वदाभ्यां नतलोकपङ्क्तेः नृपत्वदाभ्यां नतलोकपङ्क्तेः नमो नमः। श्रीगुरुपादुकाभ्यां नमो नमः। श्रीगुरुपादुकाभ्याम्।